द्वितीयोऽध्यायः। हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वा त्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्यायांस पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध उदयत्पुरुषः पादोऽस्येहाभवत् पुनः ततो विख्वं व्यक्रामत्शासनानशने अभि ततो विराडजायत विराजोऽधिपुरुषः स जातोऽत्यरिच्य तपस्साद्भूमिमथो पुरः तस्माद्ज्ञात् सर्वभूतः संवृतं बृहदाज्यं वसुस्तां सग्रे वायव्या नारण्या ग्राम्यास्सजे तस्माद्ज्ञात् सर्वभूतरेचः सामानि जनिरे छन्दागुंसि जनिरे तस्माद्यजु तस्मादजायत तस्माद्दस्वा अजायन्त जे केचो भयादतः गावो हजनिरे तस्माज्जाता अजावयः तं जन्यं बर्हिः क्षिप्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारेखयस्सजे यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः परिभ्यागुशूद्रो अजायत चन्द्रमा मनसोर्जातचक्षोः सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंसिष्णोर्द्योः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा देवाचिन्यमतन्वत वसन्तोऽस्यासीदाजाङ्घ्रिक्ष्मैद्मः शरद्वभिः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवाद्यजन्यन्तन्वानाम् अवदिन्यन् पुरुषं पशुम् जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न एहनाकं महिमानः सचन्द्र यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसा स्वविश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विददद्रूपमे इतन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसः परस्तात् त्वमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिस्वरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यक्तं विष्णन्निशाण मुम्मयिषाण सर्वलोकं मयिषाण इति रुद्रे द्वितीयोऽध्यायः। अथ द्वितीयोऽध्यायः। हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वा त्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्यायांस पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि
त्रिपादूर्ध उदेत् पुरुषः पादोऽसेहा भवत् पुनः ततो विख्वं व्यक्रामत्सासनानसने अभि ततो विराडजायत विराजो अधिपुरुषः स जातोऽत्यरिच्य तपसाद् भूमिमथो पुरः तस्माद्ज्ञात् सर्वभूतः संवृतं बृहदाज्यं वसुस्तां सग्रे वायव्या नारण्या ग्राम्या सजे तस्माद्ज्ञात् सर्वभूतरिचः सामानिजनिरे छन्दागुंसिजनिरे तस्माद्यजु तस्मादजायत तस्माद्दस्वा अजायन्त जे केचोभयादतः गावो हजनिरे तस्माज्जाता अजावयः तं जन्यं बर्हिः क्षिप्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारेखयस्सजे यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः परिभ्यागुशूद्रो अजायत चन्द्रमा मनसोर्जात चक्षोः सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंसिष्णोर्द्योः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा देवाचिन्यमतन्वत वसन्तोऽस्यासीदाजाङ्घ्रिक्मैद्मः शरद्वभिः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवाद्यजन्यन्तन्वानाम् अवदिन्यन् पुरुषं पशुं जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनाकं महिमानः सचन्द्र यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसा स्वविश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिददद्रूपमे इतन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसः परस्तात् त्वमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिस्वरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीसते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यक्तं मिश्रन्निशाण मुम्मयिषाण सर्वलोकं मयिषाण इति रुद्रे द्वितीयोऽध्यायः। द्वितीयोऽध्यायः। हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वत्र स्थित्वा त्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्यायांस पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध उदेत् पुरुषः पादोऽसेहा भवत् पुनः ततो विख्वं व्यक्रामत्सासनानसने अभि ततो विराडजायत विराजो अधिपुरुषः स जातोऽत्यरिच्य तपसाद् भूमिमथो पुरः तस्माद्ज्ञात् सर्वभूतः संवृतं बृहदाज्यं वसुस्तां सग्रे वायव्या नारण्या ग्राम्या सजे तस्माद्ज्ञात् सर्वभूतरिचः सामानिजनिरे
छन्दागुंसि जनिरे तस्माद्यजु तस्मादजायत तस्माद्दस्वा अजायन्त जे केचो भयादतः गावो हजनिरे तस्मात् अजावयः तं जन्यं बर्हिः क्षिप्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारेखयस्सजे यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः परिभ्यागुशूद्रो अजायत चन्द्रमा मनसोर्जातचक्षोः सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंसिष्णोर्द्योः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा देवाचिन्यमतन्वत वसन्तोऽस्यासीदाजाङ्घ्रिक्मैद्मः शरद्वभिः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवाद्यजन्यन्तन्वानाम् अवदिन्यन् पुरुषं पशुं जज्ञेन जन्यमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनाकं महिमानः सचन्द्र यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसा स्वविश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिददद्रूपमे इतन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसः परस्तात् त्वमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिस्वरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीसते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यक्तं विष्णन्निशाण मुम्मयिषाण सर्वलोकं मयिषाण इति रुद्रे द्वितीयोऽध्यायः। अथ द्वितीयोऽध्यायः। हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वात्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्यायांश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध उदेत्पुरुषः पादोऽस्येहाभवत् पुनः ततो विख्वं व्यक्रामत्शासनानशने अभि ततो विराडजायत विराजोऽधिपुरुषः स जातोऽत्यरिच्य तपस्सात् भूमिमथो पुरः तस्माद्ज्ञात् सर्वभूतः संवृतं बृहदाज्यम् वसुस्तां सग्रे वायव्या नारण्या ग्राम्यास्सजे तस्माद्ज्ञात् सर्वभूतरिचः सामानि जनिरे छन्दागुंसि जनिरे तस्माद्यजु तस्मादजायत तस्माद्दस्वा अजायन्त जे केचो भयादतः गावो हजनिरे तस्मात् अजावयः तं जन्यं बर्हिः क्षिप्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारेखयस्सजे यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते
ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः परिभ्यागुशूद्रो अजायत चन्द्रमा मनसोर्जातचक्षोः सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंशिष्णोर्द्योः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा देवाचिन्यमतन्वत वसन्तोऽस्यासीदाजाङ्घ्रिक्मैद्मः शरद्वभिः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवाद्यजन्यन्तन्वानाम् अवदिन्यन् पुरुषं पशुं जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्द्र यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसा स्वविश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिदद्रूपमे इतन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसः परस्तात् त्वमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिस्वरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीसते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यक्तं विष्णन्निशाण मुम्मयिषाण सर्वलोकं मयिषाण इति रुद्रे द्वितीयोऽध्यायः। अथ द्वितीयोऽध्यायः। हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्फुरित्वात्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो ज्यायांस पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध उदेत्पुरुषः पादोऽस्येहा भवत् पुनः ततो विख्वं व्यक्रामत्शासनानशने अभि ततो विराडजायत विराजो अधिपुरुषः स जातोऽत्यरिच्य तपसाद् भूमिमथो पुरः तस्माद्ज्ञात् सर्वभूतः संवृतं बृहदाज्यम् वसुस्तां सग्रे वायव्या नारण्या ग्राम्यास्सजे तस्माद्ज्ञात् सर्वभूतरिचः सामानि जनिरे छन्दागुंसि जनिरे तस्माद्यजु तस्मादजायत तस्माद्दस्वा अजायन्त जे केचो भयादतः गावो हजनिरे तस्माज्जाता अजावयः तं जन्यं बर्हिः क्षिप्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारेखयस्सजे यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः परिभ्यागुशूद्रो अजायत चन्द्रमा मनसोर्जातचक्षोः सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंशिष्णोर्द्योः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन्
यत्पुरुषेण हविषा देवाचिन्यमतन्वत वसन्तोऽस्यासीदाजाङ्घ्रिक्मैद्मः शरद्वभिः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवाद्यजन्यन्तन्वानाम् अवदिन्यन् पुरुषं पशुं जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनागं महिमानः सचन्द्र यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसा स्वविश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिददद्रूपमे इतन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसः परस्तात् त्वमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिस्वरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीसते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यक्तम् विष्णन्निशाण मुम्मयिषाण सर्वलोकं मयिषाण इति रुद्रे द्वितीयोऽध्यायः।